ஸ்ரீ லக்ஷ்மி சகஸ்ரத்திலே 6வது ஸ்தபகமான யத்ன ஸ்தபகம் சேவிக்கிறோம். ஸ்ரீ லக்ஷ்மி சகஸ்ரம் 6வது ஸ்தபகம் ரத்தனம், அதாவது பிரயத்ன ஸ்தபகம். இதற்கு முன்னால் ஸ்ரீ நிகமாந்த தேசிகனின் ஸ்ரீஸ்ருதியிலிருந்து 6வது ஸ்லோகம். उद्देश्यत्वं जननि भजतोरुज्जितोपाधिगन्धं प्रत्यक्रूपे हविषि युवयोर्येकशेषित्वयोगात् पद्मे पद्युस्तव च निगमैर्नित्यम् अन्विष्यमाणो नापश्चेतं भजति महिमा नर्तयन् मानसं नः. श्रीनिवासस्य महिषी श्रेयसे ताम् उपास्महे यदर्थमेव विदते यत्नं भूयां समच्युतः. श्रीनिवासस्य महिषी श्रेयसे ताम् उपास्महे यदर्थमेव विदते यत्नं भूयां समच्युतः. कमले कमले क्षणस्तदर्थे कठिनं कर्म करोत् असौ न किं वा कलशोदति मन्थनप्रयासात् अपरं किं श्रमदायि कर्मलोके. तव गुरुस्तनशैलभरं सदा जननि वोटुमना जगतां पिता उर्वरोद्वहन अभ्यसनाय किं तमपि मन्तरम् अम्बुनिधौ तदौ. नादत्तमध्यवनिषिध्यति किञ्चनेति निश्चिन्वता भगवतापि विवित्सरात्मा वैदेहिकामपि शिलाम् अबलां विधाय कन्या प्रधानविधि अक्षपदाय चक्रे. विद्यां फलां रघुपति पतिघाति पुत्रात् सम्प्राप्य निन्नुत समस्ततनुक्लमोऽपि अम्भातनुकलं हराम् अबलाम् इह त्वां स्वस्य ध्रुवं घटयितुं तमुपास्थ भूयः. संसन्धि पङ्क्तिरतयागविदे फलं ह्यं सोऽयं महावनि भवां जनकात्मजे त्वां प्राप्तुं व्यतात् कुशिकनन्दन यज्ञरक्षां रक्षांसि हन्ततमयन् युधि रामचन्द्रः. भगवति क्षितिपुत्री भवत्कृते भवहरोऽपि भवन् रघुनन्दनः समभवद्भवचापलदान्ततीः स इति विस्मयवन्द इहास्महे. त्वद्भ्रूपटस्य तनुषा विजितस्तु मेषो रामस्तमेव निधराम् अभिराद्धुकामः तत्प्रीतये जनकनन्दिनि तद्विपक्ष कोदण्डभङ्गम् उपहारम् इवाजहार. कर्तव्ये जनकेन मैथिली तवोद्वाहक्रमालोचने सोऽयं वागुपकारम् आरचयितेत् आलोच्य भाविस्थितिं तत्त्वं सैकपुरोहितस्य हि सदानन्दस्य हर्षाय तन्ने मातुर्ग्रावदशां हरन् रघुपति तस्योपकारं व्यदात्. सुन्दस्त्रीतनुभूसुबाहुगुहनो भग्यं तु यज्ञक्रिया प्रत्यूहं समयन् प्रहृष्य घटकं शुश्रूषया कौशिकं दुर्दर्शं शशिकण्ठमण्डनमहा दोर्दण्डकोदण्डम् अपि उर्वी नन्दिनि कण्ठयन् नुदवहत् त्वाम् अम्बरामश्रमात्.
त्वां मार्गमाणस्तदुदण्डसंसिने वृद्धाय गृध्राय रमे रघूद्वगः योग्येकयोग्यानि पदान्यदातहो सन्तोऽपि वेलाम् अधियन्ति रागतः अपि सकलशरण्यो मानिनाम् अग्रगण्यो भगवति भवदत्ते भानुवंशादिनाथः कपिमपि शरणोद्गः च कष्टं गणयति न फलार्ति गौरवं लाघवं वा त्वद्धाने जनकेन मैथिलिपुरा सुल्कीकृतं स्वामिनः पाण्यङ्गुष्ठगिनं व्यतात् पशुपते चापे गुणारोपणम् त्वत्सम्प्राप्तिसहायवानरपते प्रत्यायनार्थं त्वभूत् पादाङ्गुष्ठगिणाय दुन्दुभिधनोत् तद्धूरतक्षेपणम् निशिचरपतिमन्थं नेष्यता तद्गृहीता पुनरवनिसुते त्वां प्राप्स्यता राघवेण तरणिजमभिरातुं तत्र कार्ये सहायं सपति निरपराध साधितो हन्तवाली परो रजसि धामनि शिशिरो भुविश्चान्दसे महामहसि योगिनां दहरमन्दिरे च स्थितः तरातु हित आधरात् तव कृते कपीन्द्रागतिं प्रतीक्ष्य दिवसान् बहुनवस दृश्यमूके प्रभुः रघुकुलपतिना ते लोकनायैव सीते कृतरविसुतसेवक गोपीदत्तानुभावः वनशिखरि विहारी वानरब्रह्मचारी जलतिमपि ललङ्घे जातकेतं ललन्के द्रष्टुं त्वां ननु हन्तम् अग्निष्टाहाति आदङ्गं बहुमतिलङ्गम् आप्तवन्तं सर्वस्वायितपरिरम्भसौख्यदानात् काकुत्स्थो जननी चकार निर्व्रणं तम् दरात् उपनतं रमे दशशिरो नुजं त्वत्कृते समस्तनय कोवित सपदि संगृहीतं प्रभुः असाधिधरिपुस्तलोऽपि अभिशिषेच तं तत्पते नरः कुशलमश्नुते न खलु साहसिक्यादृते श्रीहेतो प्रथमं निजेन गुरुणा व्युत्पादितं जायसः साम्राज्यानुभवे भवेतनुजयित् एतत् विगीतक्रमम् सुग्रीवे च विभीषणे च भगवान् आम्रेडयामास तं भूमे पुत्रि भवत्कृते पितृगुणपुत्रे हि दत्ते पदम् देवी त्वदत्ते दयितं नदीनां सदां शरण्यशरणं च गच्छन् कुशेशयाक्षोभिकुशेशयत्वं प्रापत्सदा वास पदाशयेव प्रत्यानेतुम् उपागताय भवतीम् आसन्नलङ्घोषिताम् पार्सल्याधिपते विभागचकितो वारां निधिस्त्वद्गुरुः काकुत्स्थाय चिराय मार्गमदिशत् कालाग्निनेवामुना सोणाक्षेण रुषा सुशोषयिषित शीते शितैस्सायकैः प्रपात्य महतो गिरीन्
प्रसवम् अन्तरित्रेण योऽपि अधायि वसुधासुदे तदनुजस्त्वदत्तं प्रभुः अमुं बहिरिलातरैरपि तदन्नितिं पादसां कपिव्रजकरार्पितैः किमिह शेषपूर्तिं व्यतात् अङ्क्रियोर् अश्नोरविकिलफलं वानराणां नराणाम् आरद्रासिं धरितुमनसाम् अम्बसाम् अंहसां च मानार्हस्त्वाम् अकितपवनात् मानिनी मानिनीषुः काकुत्स्थोऽसौ जननि विदते कौतुकात् सेतुकार्यम् अन्तर्यस्फुटम् अनलेन वारितोऽभूत् विस्मेषां जननी विधातुमेष सेतुं त्वल्लिप्साकुलरघुनाथचोतनाथः पादोदिर्बहिरपि वारितो नलेन सेतुं देवि भवत्कृते रघुपति सृष्ट्वा जनांश्चाबुनात् एतेषां सकरान् बबाय धनुषां एष स्वभावो ध्रुवम् स्वर्गादेव भगीरथ पितृकृते पर्गाश्च लोसाबिलात् आनीतैरपुनीतलोकमखिलं काङ्गैस्तरङ्गैः प्रभोरलङ्कोटनिरोधमम्भ कृते परादेऽपि गरिष्यसीति लङ्कोपरोधं रघुवीरदासा हन्त त्वदत्तं हरयो विधेनुः प्रीतिं निनीषु प्रियदेवतां त्वां समुद्रतीरे अभिचरन् स रामः महाहवं मैथिलिवर्तयिष्यन् अयोमुखेन व्यनुनात् पलाशान् त्वल्लिप्सैव धर्मेषु आसक्तो विप्रयोगिवत्यसनीं काञ्चनधानसमृद्धिं भुवि वरदे विप्रहस्तम् अनयदिनः सदस्उदारेऽपि अधिकायमानः महालये सत्यपितोरणाग्रे जयश्रिया हन्त फलाद्वृतोऽपि त्वय्येव विन्यस्तमनासनातः विष्णुस्वयं त्वद्विरहासहिष्णुः अपां सुलेहं सकुलावतंसः तपःस्वरूपस्य कृतप्रभेतं निनिन्द भूनन्दिनि मेघनाथम् उच्चैरावणपुष्टकुम्भस्तव देवि कुम्भिनीतनये सत्यस्तनवैरीति क्रोधात् तेनं जगान रघुनाथः लोकव्रतालम्बकं कुम्भकर्णं लुम्बन्नम्ब त्वत्कृते रामचन्द्रः अर्थादेश त्वज्जनन्यातरण्या भूरिं भारं देवि दूरीचकार निर्णीय भूयस्तरपुण्यलभ्यं रामक्षमा पुत्रिसमागमं ते नीत्वा हवं पुण्यजनान् अनेकान् अकारयत् सर्वनिता विवाहम् धर्मं हि पूर्वम् अवलम्प्य कृते जनन्याः कालं निनाय कुतुकात् अतिकाननं यः देवी त्वदत्तम् अवलम्प्य तमेव रामः कालं निनाय कुतुकादतिकाननं सः पापपञ्चकनिरासहेतुना
सेतुना तव कृते महीसुते येद्यपापदशकं विनाशयन् ईशिता चतुरधाम दर्शयत् परमार्थयितुं हुतासनात् श्रियमिच्छे चेतिति साधु भाषितं भवतीं श्रियम् अम्ब पावकात् जगृहे जानकी लक्ष्मणाग्रजः प्राणव्ययं कृतवतः प्लवङ्गां स्वदर्थं भूयोऽपि जानकी जिजीवयिषुश्च रामः बभ्रे वरं त्रिजगतां भरतोऽपि देवान् कार्यार्थिनो हि पुरुषस्य कुतो बलेपः काकुत्स्थगमनीयभूषणमणि सौमाग्रयः हेमातिभिः तोषं देवि निनाय वानरपटान् त्वत्कार्यधुर्यान् प्रभुः एतत् युक्तमिदं तु विस्मयकरं यत्सर्वनिर्वाहिणे रङ्गं हन्त विभीषणाय दिदिशे रत्नादियोग्याय सः अवतारान् दश भगवान् अपद्यभूतं जगत्समस्तं ते त्रातुं मातरकाशीत् त्वदिष्टकरणादृतेन तस्य फलम् अवतारान् दश भगवान् अपद्यभूतं जगत्समस्तं ते त्रातुं मातरकाशीत् त्वदिष्टकरणादृतेन तस्य फलम् इति श्रीमद्वेङ्कटाद्रि विरचिते श्रीलक्ष्मीसहस्रे यत्नस्तबकः।